ताः खादन्ति एताः प्रार्थयन्ति। ताः हसन्ति एताः पठन्ति। ताः धावन्ति एताः पश्यन्ति। ताः पिबन्ति एताः लिखन्ति। ताः क्रीडन्ति एताः चलन्ति। ताः खादन्ति एताः प्रार्थयन्ति। Those women eat, these women pray. ताः हसन्ति एताः पठन्ति। Those women laugh, these women read. ताः धावन्ति एताः पश्यन्ति। Those women run, these women see. ताः पिबन्ति एताः लिखन्ति। Those women drink, these women write. ताः क्रीडन्ति एताः चलन्ति। Those women play,